Viewers, our second session is a video talk by K.S. Maheshwaran in Sanskrit on the Sutra Prasthana Samarthana, establishing the importance of Brahma Sutra and its Bhashya. Dr. K.S. Maheshwaran Nambudiri is an assistant professor in Advaita Vedanta, the Madras Sanskrit College. He specializes in Purva Mimamsa and Advaita Vedanta. He completed his PhD under the guidance of K. Ganapati Bhatt, and the topic was Brahma Sutra Bhashya Bhamatmya Mimamsa Nyaya Sancharaha. He has participated in many Vakyartha Sadas and has won awards from prestigious institutions. He has also published a book, Adhyasa Bhashya Tatparya Vichara. Maheshwar ji is also interested in Carnatic and Kathakali music, having learned it, and he can also play the ghatam. He is currently rigorously training 6 disciples in Shastras in the Gurukula system and preparing them for Shastra Sabha examinations. The talk will be in Sanskrit, but Nagarajan Paturi ji has kindly offered to translate the talk for us at the end of the video session. So please stay back and enjoy this session. Shri Gurubhyo Namah. Advaita Academy द्वारा प्रचाल्यमाने अस्मिन् महोत्सवे वन्नस् फेस्टिवल ऑफ वन्नस् इत्येवं संहिते अस्मिन् अद्वैत दर्शन प्रचारण महोत्सवे भागं गृहीत्वा तन्निर्वाहकाणां निर्देशमनुसृत्य अहमपि कञ्चन अद्वैत विषयं प्रस्तोतुम् उत्सहे। जानन्त्येव भवन्तः यत् अस्ति अस्माकं दर्शनस्य स्तम्भायमानं प्रस्थानत्रयं नाम तत्र तृतीयं सूत्रप्रस्थानं यदस्ति तदधिकृत्य केचन एकम् आक्षेपं कुर्वन्ति। तम् आक्षेपम् अनूद्य तस्य समाधानं कर्तुं कथं निरूपणीयम् इत्येतदहं किञ्चित् प्रस्तोतुम् इच्छामि। तथा हि यदा एतेषां ब्रह्मसूत्राणां भगवता बादरायणेन प्रणीतानां ब्रह्मसूत्राणां तात्पर्यं विचारयामः तदा विशिष्य एतेषां सूत्राणाम् अद्वैतदर्शने तात्पर्यमस्ति इति नैव अवगन्तुं शक्यते इत्याक्षेपः। यद्यपि अद्वैतभिन्नमतेषु तात्पर्यमस्ति इत्यपि विशिष्य नावगन्तुं शक्यते तत् यथाकथञ्चिदस्तु नाम, परन्तु अद्वैतिभिस्तावत् एतेषां सूत्राणाम् अद्वैते एव तात्पर्यम् इत्येतत् निरूपणीयमस्ति, तच्च अशक्यं निरूपयितुम् इत्याक्षेपकर्तॄणाम् आशयः। कुतः ते एवं वदन्ति इति चेत् पश्यन्तु, अद्वैततत्त्वम् इत्येतत् अत्यन्तं लोकविलक्षणं तत्त्वं। जगन्मिथ्यात्वम् इत्येतत् सर्वं लोके सामान्ययुक्त्या नैव प्रतिपत्तुं शक्यम्। तथा स्थितम् इमं सिद्धान्तं प्रदर्शयितुं कामः यदि स्यात् भगवान् बादरायणः, तर्हि किमर्थं तेन स्पष्टानि सूत्राणि कृत्वा एतत् सिद्धान्तप्रतिपादकानि स्पष्टाक्षराणि सूत्राणि कृत्वा तं सिद्धान्तं सः मुनिः लोकान् न बोधयेत्। इत्युक्ते ब्रह्मैव सत्यं, जीवो ब्रह्मैव, जगन्मिथ्यैव, आत्मनानात्वं नास्ति इत्येवं विधं सूत्रं किमर्थं सः न रचयति। स्वाधीने शब्दप्रयोगे महामुनिना तादृशम् एकमपि सूत्रं न प्रणीतम्। सूत्रकारस्तु किमपि सूचयन् दृश्यते, तेन सूचितं किमिति स्पष्टं नावगच्छामः। तस्मात् एतेषां सूत्राणां विशिष्य अद्वैततात्पर्यकत्वमपि कथम् अवसीयते इति प्रष्टॄणाम् आशयः। तेषां प्रश्नस्य बीजभूतं मौढ्यं किमिति प्रथमतः पर्यालोचनीयम्। तत्पर्यालोचनेन अस्य प्रश्नस्य समाधानमपि लब्धं भवति। तथा हि अस्माकम् आस्तिकदर्शनेषु अथवा नास्तिकदर्शनान्यपि गृह्णीमः, तेषु च
सूत्राणि सन्ति। तेषां सर्वेषां सूत्राणाम् एकविधत्वमेव इति भ्रान्त्या अयं प्रश्नः उत्थितः वर्तते। परन्तु तथा न। अन्येषां सूत्राणां मीमांसासूत्राणां च अस्ति महद्वैलक्षण्यम् इत्येतत् प्रथमतः तेषां सविधे प्रतिबोधनीयम्। तथा हि जैमिनिना बादरायणेन च मीमांसासूत्राणि प्रणीतानि वर्तन्ते। मीमांसासूत्राणि इत्युक्ते न्यायसूत्राणि इत्यर्थः। मीमांसासूत्राणि इत्युक्ते न्यायप्रतिपादकानि सूत्राणि इत्यर्थः। परन्तु न्यायदर्शनस्य वैशेषिकदर्शनस्य भगवतः पाणिनेश्च यानि सूत्राणि तानि सूत्राणि न न्यायसूत्राणि किन्तु तानि उपदेशसूत्राणि इति वदन्ति। उपदेश इति कुत्र उच्यते? यत्र साक्षात् तत्त्वं बोध्यते, उपस्थाप्यते। वाक्यं श्रुत्वा मया उपदेशप्राप्तः इति प्रतीयते। तथाविधानि सूत्राणि तानि वर्तन्ते। तत् प्रत्यक्षतः एव प्रथमतः एव अस्माभिः दृष्ट्वा अवगन्तुं शक्यम्। प्रमाणप्रमेय संशय प्रयोजन इत्यादि सूत्रं कृत्वा तस्य दर्शनस्य प्रमेयं सर्वं सः उपस्थापयति भगवान् गौतमः। अग्रे च एकैकं तत्त्वमादाय तस्य स्वरूपं दर्शयति। एवं कणादोपि एवं पाणिनिरपि नियमान् विधत्ते। एवञ्च विधिसूत्राणि अज्ञातं प्रमेयम् एतत् शास्त्रीयं प्रमेयं क्रमेण सः बोधयति। तदर्थमेव तानि सूत्राणि तैस्तैः प्रणीतानि वर्तन्ते। परन्तु जैमिनिर्वा बादरायणो वा क्रमेण एतद्दर्शनीयसिद्धान्तानाम् उपस्थापनाय सूत्राणि न प्रणीतानि। अत एव मीमांसादर्शने प्रतिपाद्यो यो धर्मः तस्मिन् धर्मे किं प्रमाणमिति पृष्टे कोऽपि मीमांसकः जैमिनीयं सूत्रं न प्रदर्शयति, किन्तु विधिवाक्यं प्रदर्शयति। एवमेव ब्रह्मस्वरूपे वा जगन्मिथ्यात्वे वा जीवब्रह्म ऐक्ये वा किं प्रमाणमिति पृष्टे कोऽपि वेदान्ती प्रमाणत्वेन बादरायणसूत्रं न प्रदर्शयति, किन्तु श्रुतिवाक्यम् उपनिषद्वाक्यं प्रदर्शयति। परन्तु न्यायदर्शने अन्ततो गत्वा परमप्रमाणत्वेन एतन् न्यायदर्शनप्रमेयम् इत्यत्र परमप्रमाणं किम् इति पृष्टे गौतमीयं सूत्रम् उदाहरति नैयायिकः। सूत्रम् उदाहर्तव्यम् अवश्यं तेन। एवमेव वैशेषिकदर्शने परमप्रमाणं भवति काणादं सूत्रम्। एवमेव पाणिनीयं सूत्रमपि। यतः सूत्रकारेण तत्तद्दर्शनप्रमेयाः उपदिष्टाः वर्तन्ते। परन्तु मीमांसादर्शनप्रमेयानाम् उपदेशार्थं जैमिनिना सूत्राणि न प्रणीतानि। बादरायणेनापि वेदान्तदर्शनप्रमेयानां क्रमेण निर्देशार्थम् उपस्थापनार्थं ब्रह्मसूत्राणि न प्रणीतानि इति समाधानम्। एवञ्च एतेषु सूत्रेषु साक्षात् वेदान्ततत्त्वप्रतिपादकं किमपि सूत्रं स्पष्टाक्षरं नोपलभ्यते इत्येतत् सूत्रकाराणां न्यूनता इत्येतत् वक्तुं न शक्यते इति स्थितम्। तर्हि इतः परं तेषां सूत्राणां कः उपयोगः, किमर्थं तानि प्रणीतानि, तेषां सूत्राणां स्वातन्त्र्येण प्रमाणत्वं यदि नाङ्गीक्रियते, प्रमाणसहकारित्वमेव अङ्गीक्रियते यदि भवतां मतं, तर्हि कथम् एतत् सर्वम् उपपद्यते इत्येतत् निरूपणीयम् अस्ति। मुमुक्षुणा यद्यदवगन्तव्यं तत्सर्वं वेदान्तवाक्यैः इत्युक्ते उपनिषद्वाक्यैरेव निरूपितमस्ति, उपदिष्टमस्ति इति स्थितिः। सिद्धवस्तुतात्पर्यकाणि तानि वाक्यानि यद्यद् वेदान्तप्रमेयजातं तत्सर्वम् उपदिशन्ति। तर्हि तत एव उपदेशः प्राप्तुं शक्यते। वेदान्तप्रमेयम् ईदृशम् इत्यत्र तदुपदेशनतात्पर्यिका श्रुतिरेव प्रमाणत्वेन वक्तव्या अथवा श्रुतार्थापत्तिप्रमाणत्वेन वक्तव्या इत्यस्ति। एवं तर्हि सूत्रेण किं कार्यम् इत्युक्ते सूत्राणि तत्र उपकुर्वन्ति इति वयं निरूपयामः। यतोहि
यस्य तु पुरुषस्य वाक्यतात्पर्यं न ज्ञायते अथवा वाक्यतात्पर्यविषये कश्चित् सन्देहो वर्तते अथवा वाक्यतात्पर्यविषये भ्रमो वर्तते तेन पुरुषेण वेदान्तवाक्यैः उपदिश्यमानमपि तत्त्वं यथावत् बोद्धुं न शक्यम् इत्यस्ति। तर्हि तस्य सन्देहः निवारणीयः। तत् सन्देहनिवारणं कथं कर्तव्यम् इत्युक्ते न्यायपर्यालोचनया कर्तव्यम्। तात्पर्यनिर्णायकानां न्यायानाम् अनुसन्धानेन सन्देहनिवारणं कर्तव्यम्। तदर्थं निर्णायकेषु न्यायेषु अस्माकं व्युत्पत्तिरपेक्षिता। एतादृशीं व्युत्पत्तिं सम्पादयितुं सूत्राणि शारीरकसूत्राणि प्रवृत्तानि वर्तन्ते, मीमांसासूत्राणि प्रवृत्तानि वर्तन्ते। अतएव ब्रह्मसूत्राणामपि मीमांसासूत्रम् इति संज्ञा युज्यते। मीमांसा नाम विचारः। विचारप्रक्रियायां व्युत्पादनार्थम् अस्मान् व्युत्पादयितुम् अपेक्षितानां न्यायानां संग्राहकाणि इमानि सूत्राणि इति वयं निरूपयामः। तथा च तेषां न्यायानां व्युत्पादनार्थं सूत्राणि भगवता बादरायणेन विरचितानि इति तात्पर्यम्। एवञ्च एवं रूपेण उक्तप्रक्रियां मनसि निधाय यदा वयं पश्यामः तदा एतेषां सूत्राणां परम्परया वेदान्तवाक्येन तात्पर्यप्रमा विशिष्टेन वेदान्तवाक्येन शाब्दबोधे जननीये तत्र सूत्राणाम् उपयोगः अनया परम्परया उपपादयितुं शक्यते इति वयं निश्चिनुमः। एवं स्थिते सूत्राणां स्थाने तत्र सूत्राणि प्रमां जनयन्ति इति वक्तुं न शक्यते इति कृत्वा सूत्राणां प्रमाणत्वव्यवहारो नास्ति इति साम्प्रदायिकाः वदन्ति। प्रमाणम् इति किमुच्यते? प्रमां प्रति करणं प्रमाणमित्युच्यते। यदि सूत्राणां स्वातन्त्र्येण प्रमाणत्वं वक्तव्यं तर्हि इमानि सूत्राणि कां प्रमां जनयन्ति इति भवता निरूपणीयमस्ति। तच्च निरूपयितुं न शक्यते इति साम्प्रदायिकानाम् आशयः। तथा हि यदि जगन्मिथ्यात्वं प्रमेयं, यदि वा जीवब्रह्म ऐक्यं प्रमेयं, यदि वा ब्रह्मणः अद्वितीयत्वं प्रमेयं, यत्किमपि वा भवतु वेदान्तप्रमेयं, तादृशप्रमेयविषयकप्रमां जनयितुं सन्ति वेदान्तवाक्यानि प्रमाणभूतानि। तथा च वेदान्ततत्त्वविषयकप्रमां प्रति करणानि कानि इति पृष्टे वेदान्तवाक्यानि उपनिषद्वाक्यानि इति खलु वक्तव्यं, न तु बादरायणसूत्रम् इति। तस्मात् तत्र प्रामाण्यं बादरायणसूत्राणां न वक्तुं शक्यते। तदा तदुपरि प्रष्टव्यं वेदान्ततत्त्वविषयकप्रमां प्रति इमानि प्रमाणानि मा भवन्तु, तथापि वेदान्तवाक्यतात्पर्यसन्देहे जाते तात्पर्यज्ञानं जनयितुं खलु सूत्राणि स्थितानि। तर्हि तात्पर्यप्रमितिः पूर्वम् अपेक्षते, तात्पर्यप्रमा अपेक्षते। तादृशवेदान्तवाक्यतात्पर्यज्ञानं प्रति, तात्पर्यप्रमां प्रति सूत्राणि करणभूतानि भवन्ति इति निरूपयितुं शक्यते किल इति चेत् न, तदपि निरूपयितुं न शक्यते। सावधानम् इदम् अवगन्तव्यं। वेदान्तसूत्राणि अप्रमाणानि इति उक्तम् इति न इत्येव उच्यते, परन्तु तस्य अभिप्रायः एवं सूक्ष्मेक्षिकया अवगन्तव्यः। आपाततः तस्य अर्थो न ग्राह्यः। विशिष्य कां प्रमां प्रति करणभूतानि इति निरूपयितुं न शक्यते इति तत्र आशयः अवगन्तव्यः। तथा हि वेदान्तवाक्यतात्पर्यप्रमां प्रति सूत्राणां करणत्वं वक्तुं शक्यते वा इति पृष्टे तदपि न शक्यते। कुतो न शक्यते इति चेत् वेदान्तवाक्यतात्पर्यप्रमा कथं जायते? न्यायानुसन्धानेन जायते। तर्हि न्यायानुसन्धानमेव तत्र करणमिति वक्तव्यं। न्यायज्ञानेन खलु प्रमा भवति। तर्हि न्यायज्ञानं वेदान्ततात्पर्यप्रमां जनयति इति वक्तव्यं। न्यायज्ञानं नाम तर्कज्ञानम् इति वा किञ्चित् वक्तव्यं।
तत् ज्ञानमेव तत्र करणमिति वक्तव्यम् उपकारकमिति वा वक्तव्यं तत्र करणत्वे यदि क्लेशो भवति तर्हि तत्र उपकारकत्वरूपेणापि तदेव चिन्तयितुं शक्यते न तु विशिष्य ब्रह्मसूत्रम् अस्तु तर्हि न्यायज्ञानं भवतां कथम् उत्पन्नम् इत्युक्ते ब्रह्मसूत्रं श्रुत्वा खलु उत्पन्नं तस्मात् न्यायज्ञानं प्रति ब्रह्मसूत्राणि करणभूतानि भवन्ति इति वक्तुं शक्यते वा इत्युक्ते तदपि न शक्यते यतोहि सूत्रात् साक्षात् न्यायज्ञानं जायते इति केन वा वक्तुं शक्यते यथा उदाहरणार्थम् आकाशाधिकरणम् इत्येकम् अधिकरणमस्ति अस्मिन् अधिकरणे अस्य लोकस्य का गतिरित्य आकाश इति होवाच इत्यादि वाक्यानां विचारं कृत्वा एतद्वाक्यं ब्रह्मतात्पर्यकम् इति निश्चयः क्रियते एतत् तात्पर्यनिश्चयो वा एतादृशशाब्दबोधो वा कथम् अस्माभिः सम्पाद्यते इत्युक्ते प्रथमतः शाब्दबोधं प्रति तात्पर्यज्ञानम् अपेक्षते तादृशतात्पर्यज्ञानं प्रति न्यायानुसन्धानम् अपेक्षते न्यायानुसन्धानं सूत्रैर्जायते इति वक्तुं शक्यते वा इति परीक्षणीयं न शक्यते इति ब्रूमः कुतः इत्युक्ते अत्र अपेक्षितः न्यायः भवति अस्य अधिकरणस्य न्यायः इति वक्तव्यं किल कश्चित् न्यायः वक्तव्यः सः न्यायः एवं रूपः लिङ्गम् अनन्यथा सिद्धं लिङ्गम् अन्यथा सिद्धश्रुत्यपेक्षया प्रबलम् उपक्रमस्थितया स्थितत्वेपि श्रुतिस्तत्र दुर्बला एवञ्च उपक्रमस्थितम् अपि उपक्रमस्थिता अपि श्रुतिः यदि अन्यथा सिद्धा भवति तर्हि अनन्यथा सिद्धैः अनेकैः लिङ्गैरपि सा बाध्यते श्रुतिरपि सा लिङ्गेन बाध्यते एवं रूपं न्यायम् अनुसन्धाय कश्चित् परीक्षकः तत्र अधिकरणे विषयवाक्यं यदुपात्तं तस्य अर्थनिर्णयं करोति इति वक्तव्यम् अयं न्यायः अनेन सूत्रेण प्रतिपाद्यते इति यदि वक्तव्यं तर्हि एतन्न्यायघटकानां पदार्थानां सर्वेषाम् उपस्थापकाः शब्दाः तत्र सन्ति वा इति वदन्तु अवश्यं न सन्ति आकाशस्तल्लिङ्गात् इत्येतावन्मात्रं सूत्रं तर्हि एतन्न्यायसूचकः कश्चन शब्दो वर्तते इत्येतावन्मात्रेण अस्य सूत्रत्वव्यवहारः कर्तव्यः अत एव सूचनात् सूत्रमाहुः इत्युक्तम् एवञ्च शब्दप्रमाणविधया इदं सूत्रम् एतस्य न्यायस्य उपस्थापनं करोति इति वक्तुं शक्यं वा अवश्यं न शक्यं तस्मात् यथा इदं सूत्रं कतिपयपदघटितं तत् पूर्णं न्यायविषयकं शाब्दबोधं न जनयितुं प्रभवति इति स्थिते तादृशन्यायप्रमां प्रत्यपि सूत्रस्य करणत्वं नैव वक्तुं शक्यते इत्यागतम् यथा परार्थानुमाने नैयायिकैः उच्यते पञ्चावयववाक्यानि प्रयुज्यन्ते तानि वाक्यानि स्वकीयं शाब्दबोधम् उपस्थापयन्ति जनयन्ति ततः कश्चन मानसपरामर्शो जायते अनुमितिर्जायते इति इदानीम् एतेषां वाक्यानां केवलं परामर्श उपस्थापकत्वं वर्तते परम्परया परामर्शप्रयोजकत्वमस्ति इत्येतावन्मात्रेण उपयोगः कृतः न तु साक्षात् अनुमितिं प्रति शब्दप्रमाणविधया उपकारकम् इति कृत्वा अन्यथा अनुमितेः शाब्दबोधत्वमेव स्यात् तद्वदेव वाक्यतात्पर्यप्रमां प्रति न्यायानुसन्धानम् अपेक्षते तादृशन्यायं सूचयन्ति सूत्राणि इत्येव पञ्चावयववाक्यापेक्षयापि पृष्ठतो गतं यतोहि पञ्चावयववाक्यानि शाब्दबोधं जनयन्ति सूत्राणि न्यायविषयकं शाब्दबोधमपि साकल्येन जनयितुं न प्रभवन्ति इति स्थितिरस्ति तर्हि सूत्रात् किमपि शाब्दबोधो न जायते वा इति पृष्टे जायते अपेक्षितं पदम् अध्याहृत्य कश्चित् शाब्दबोधः सम्पादनीयः तस्मात् इत्युक्ते यादृशे शाब्दबोधे जाते सूत्रं न्यायः सूचितः स्यात् तादृशः कश्चन शाब्दबोधः सूत्रेभ्यः सम्पादनीयः इत्यत्र विवादो नास्ति अध्याहारादिकं कृत्वा परन्तु अयं शाब्दबोधः पूर्णतया न्यायविषयको भवति इत्येतं निरूपयितुं न शक्यते इति मम कथनस्य तात्पर्यमस्ति एवञ्च तर्हि सूत्राणां का स्थितिः इदानीं जाता इति किञ्चित् पश्यन्तु एते न्यायाः समग्ररूपेण पूर्णरूपेण सूत्रैः नोपस्थाप्यन्ते
तर्हि न्याया कथं ज्ञायन्ते अस्माभिः इत्युक्ते सम्प्रदायपरम्परयैव ज्ञायन्ते इत्यवगन्तव्यं। तथा च सम्प्रदायपरम्परया वाक्यतात्पर्यनिर्णायकानां न्यायानाम् अवगमे सति अवगतानां तेषां न्यायानां केवलं सङ्ग्रथनाय सूचनाय सूत्राणि भगवता प्रणीतानि इत्येतावन्मात्रेण सूत्राणाम् उपकारो वक्तव्यः। अत एव तत्र कतिपय न्यायसूचनाय अपेक्षित कतिपय पदविन्यासमात्रेण पदानि घटयित्वा कतिपयपदानि घटयित्वा भगवता बादरायणेन सूत्राणि कृतानि इति कृत्वा सूत्रं पूर्णं वाक्यमित्येव वक्तुं न शक्यते। परन्तु वाक्यत्वं तत्र अस्ति इत्यनुसन्धाय अस्माभिः तत्र अपेक्षितं पदमध्याहृत्य शाब्दबोधः कश्चित् शाब्दबोधः सम्पाद्यते इत्येतावन्मात्रमेव। तथा च सम्प्रदायपरम्परया प्राप्तस्य न्यायस्य अनुसन्धानार्थम् अपेक्षितं कञ्चित् शाब्दबोधं जनयन्ति इमानि सूत्राणि वेदान्तवाक्येन तत्त्वप्रमां जनयितुम् उपकुर्वन्ति परम्परया उपकुर्वन्ति इत्येव स्थितिरायाता इति कृत्वा सूत्राणां प्रामाण्यं यदि वक्तव्यं निष्कृष्टरूपेण वक्तव्यं तर्हि कां प्रमां प्रति इमानि प्रमाणानि भवन्ति इत्येतत् निरूपयितुम् अशक्यम् इति कृत्वा सूत्राणाम् अन्ततो गत्वा सहकारित्वमात्रमेव वक्तव्यम् इति स्थितिः। अयः स्वभावः वर्तते। सः केवलं बादरायणसूत्राणाम् इत्येव न, किन्तु जैमिनीयसूत्राणामपि अयमेव स्वभावः। अत एव मया अत्र प्रमाणं प्रदृश्यते। साक्षात् शबरमुनेः वाक्यं भगवता शबरमुनिना चोदनालक्षणोऽर्थो धर्मः इत्येतस्य सूत्रस्य अन्ते किञ्चित् लिखितं। तत्र तेषामेव वाक्यमहं पठामि। तत्र सन्दर्भः एतादृशः आसीत्। चोदनालक्षणोऽर्थो धर्मः इति इदं सूत्रम् अर्थद्वयम् उपस्थापयति इत्यपेक्षते। यद्येवम् अर्थद्वयम् उपस्थापयेत् तर्हि सूत्रे वाक्यभेदः दोषो भवति किल, वाक्यं भिद्येत किल इति शङ्कामुद्भाव्य तत्र कथं समाधानं वदति इति पश्यन्तु। अहं पठामि। ननु अशक्तमिदं सूत्रम् इमौ अर्थौ अभिवदितुं चोदनालक्षणोऽर्थो धर्मः न इन्द्रियादिलक्षणः इति, अर्थश्च धर्मः न अनर्थः इति। पश्यन्तु, एवम् अर्थद्वयं यदि अपेक्षते एकस्मात् सूत्रात् एकस्मात् वाक्यात् तर्हि अत्र वाक्यभेदो भवति इत्याशङ्का उद्भाव्यते। एकं हि इदं वाक्यं तदेवं सति भिद्येत इति इदं चोद्यं। तत्र समाधानं दीयते। उच्यते यत्र वाक्यादर्थोऽवगम्यते तत्र एवं, तत्तु वैदिकेषु न सूत्रेषु। पश्यन्तु किमुक्तं, यत्र वाक्यादर्थः अवगम्यते तत्र एवं नाम एतादृशचोद्यम् अवकाशं लभते। तत्तु वैदिकेषु, वैदिकेभ्यो वाक्येभ्यः साक्षात् अवगन्तव्यः अर्थः अवगम्यते, न सूत्रेषु। कुतः? अन्यतः अवगते अर्थे सूत्रम् एवमर्थमिदम् इत्यवगम्यते। अन्यतः अर्थे अवगते सति तस्य अनुवादमात्रं कथञ्चित् करोति सूत्रम् इत्यभिप्रायः। कथञ्चित् करोति इति कुतः इत्युक्ते लिखन्ति अन्यतः अवगते अर्थे सूत्रम् एवमर्थमिदम् इत्यवगम्यते। इदं सूत्रम् एवमर्थकम् इत्येतद् अवगम्यते। तेन च एकदेशः सूत्र्यते इति सूत्रम्। अत एव एकदेशः अवगन्तव्यस्य अर्थस्य एकदेशः सूत्र्यते इत्यभिप्रायेण एव सूत्रमित्युच्यते। तत्र भिन्नयोरेव वाक्ययोः इमौ एकदेशौ इत्यवगन्तव्यम्। भिन्नाभ्यां वाक्याभ्यां प्रतिपादनीययोः अर्थयोः लाघवेन एकदेशं गृहीत्वा भगवान् जैमिनिः सूत्रं कृतवान् इत्यवगन्तव्यम् इति शबरस्वामिनः आशयः। इदं तुल्यं बादरायणसूत्रेष्वपि इति अवगन्तव्यम्। तस्मादेव सूत्राणां साक्षात् प्रमाणत्वव्यवहारः, वेदान्ततत्त्वप्रमितिं प्रति प्रमाणत्वव्यवहारः भगवत्पादैरपि न कृतः।
यथा च अयमर्थः सर्वेषां वेदान्तवाक्यानां तथा वयमस्यां शारीरकमीमांसायां प्रतिपादयिष्यामः इति भगवत्पादैरुक्तम्। इत्युक्ते वेदान्तवाक्यानाम् अयमर्थः, अयमर्थो नाम आत्मैकत्वविद्या प्रतिपत्तये हि सर्वे वेदान्ताः आरभ्यन्ते इत्युक्त्वा अयमर्थः सर्वेषां वेदान्तवाक्यानां यथा स्यात् तथा वयमस्यां शारीरकमीमांसायां प्रदर्शयिष्यामः इति भगवत्पादाः लिखन्ति। तथा च आत्मैकत्वविद्याप्रतिपत्तिं प्रति साक्षात् प्रमाणं किं? न सूत्रम्। आत्मैकत्वविद्याप्रतिपत्तये सर्वे वेदान्ताः आरभ्यन्ते, न सूत्राणि। सूत्राणि तर्हि किमर्थम् आरभ्यन्ते? आत्मैकत्वविद्याप्रतिपत्त्यर्थम् आरब्धेषु वेदान्तवाक्येषु तात्पर्यभ्रमो वा तात्पर्यसंशयो यदा भवति तादृशतात्पर्यसंशयनिवृत्त्यर्थं किमपेक्षते? न्यायानुसन्धानमपेक्षते। तादृशन्यायानुसन्धानार्थं न्यायज्ञानमपेक्षते। न्यायज्ञानञ्च परम्पराया उपदेशेन प्राप्तमस्ति। तेषाम् उपदेशानां सङ्ग्रहाय सूचनाय सूत्राणि प्रवर्तन्ते। एवञ्च सूत्राणां तत् सूचकत्वं यथा स्यात् तथा वयम् अस्यां शारीरकमीमांसायां प्रदर्शयिष्यामः। सूत्रेण सूचितं न्यायं स्वीकृत्य वेदान्तवाक्यानाम् आत्मैकत्वविद्याप्रतिपत्तिपरत्वं निरूप्य प्रदर्शयिष्यामः इति भगवत्पादानां वाक्यस्य आशयः। तस्मात् एतेन इदं परिसमाप्यते अयं विचारः। अनेन विचारेण इदं समाधानम् अस्माकं पुरतः निष्कृष्टरूपेण लब्धमस्ति। कथमिति सूत्रेषु सूत्राक्षरैः वेदान्ततत्त्वानि साक्षात् प्रतिपादनीयानि इति अयं निर्बन्धः उपदेशप्रधानेषु सूत्रेषु एव द्रष्टव्यः, न तु न्यायसूचनपरेषु सूत्रेषु। अत एव अत्र पूर्वपक्षः सिद्धान्तः इत्येवं क्रमः। सूत्रकारः कदापि न उपदिशति किन्तु सिद्धान्तन्यायं प्रदर्शयति। एवमेव पूर्वपक्षन्यायं प्रदर्शयति। न्यायं प्रदर्शयन् सूत्रकारः विचारप्रक्रियायाम् अस्मान् व्युत्पादयति इति दृश्यते। तथा च एवं स्वभावानि इमानि सूत्राणि इत्यवगत्य पूर्वोक्तानां संशयानां निवारणं कर्तव्यम् इत्येतावता इदं निरूपणम् अत्र उपसंह्रियते। ओम तत्सत्। Yeah, translate. Namaste. I think all of you have followed the Sanskrit video talk by Dr. Maheshwaran. I'm feeling ecstatic to translate this profound and highly scholarly and rigorous methodological talk by Dr. Maheshwaran. He is one of the topmost scholars of Vinamsa and Vedanta among the younger generation of scholars. He, for today's talk, has chosen, as their method goes, as the Shastric method goes, they choose a Purva Paksha, the other side's argument, and they go on countering that argument through various logical procedures. The Purva Paksha, the other side's argument that he chooses for today is, if Brahma Sutras are proposing Advaita Vedanta, why Brahma Sutras do not have a sutra directly, a sutra statement directly, stating things like Brahma Satyam, Jagan Mithya, Jiva Brahmaiva Naparaha, all these statements of Advaita, why are they not directly stated by the Badarayana, the Sutrakara of Brahma Sutras? This is the question of the other side. And Dr. Maheshwaran says, the weakness of this argument, the problem with this argument is that
the other side does not realize that Brahma Sutras are not content stating books. Brahma Sutras are similar to Jaimini's Mimamsa Sutras. Both Jaimini Sutras of Mimamsa and Badarayana Sutras of Shariraka Sutras, both are Mimamsa Sutras, and these sutras are only Nyaya Pratipadaka Sutras. They are the method stating sutras, but they are not the content stating sutras. And then while talking about this, Dr. Maheshwaran goes on to say that are there any books which are directly content stating books? Then he says yes. Panini's Sutras, Gautama's Nyaya Sutras, Kanada's Vaisheshika Sutras, they are directly telling you what is knowable. Prameya, what is knowable is being directly stated by the sutras of Gautama's Nyaya or Kanada's Vaisheshika or Panini's Vyakarana. Whereas Brahma Sutra sutras and the Jaimini Sutras are not like that. If you take a Nyaya Sutra, it tells you this is what you have to know, and the student of Nyaya would say, yes, this is what my Nyaya Sutra states, and this is what I know from the Nyaya Sutra. But such knowable is not directly stated by Brahma Sutras. Then what is the purpose of Brahma Sutras? Brahma Sutras, like Mimamsa Sutras, are providing only hermeneutical tools, interpretive tools for something else. What is that something else? That something else is the Vedanta in the Upanishads. Upanishads have the content. What is to be known is there in the Upanishads, and how to know that content in the Upanishads, to that only tools are provided, instruments are provided, methodological instruments, interpretative technique instruments are provided in the Brahma Sutras. So that is the reason why Brahma Sutras do not state anything directly by themselves. So Brahma Sutras are content that the what is to be stated has already been stated in the Upanishads, and those Upanishads in the Vedanta part, they are whatever, whether it is Brahma Satyam, Jagan Mithya, or whatever Advaitic statements or any content, it has to be looked for or searched for in the Upanishads, not in the Brahma Sutras. And to make an argument about this further, Maheshwaranji says that if you see Brahma Sutras, every sutra only tells you uh, a method of how to arrive at the conclusions from by interpreting certain Upanishad Vakya. While explaining this, he goes on to take the example of Akashadhikarana, and there in the sutra it is said that Akasha is being known through Linga. And then he says, what is the purpose of this? This sutra is only telling you using the Mimamsa methods. Mimamsa, Purva Mimamsa has already given you all the tools like Upakrama, Linga, and all that. Then using that, those methods only and those technical terms only, this sutra is telling you that because Upakrama has already given you a basis for identifying Akasha, and after Upakrama, then Upakrama is introduction, the basic first part of any proposition. So because that first part of the proposition has already given you a lead to identifying Akasha, and then you have to, through the Linga is the indicators. Through the indicators, you are able to identify Akasha. So this is an example to show that Brahma Sutras are not directly telling you any content.
They are not communicating any content to you. They are only showing that, okay, use this method, the method of indicator, the method of introductory basis, which is already there. All these things are already provided in the Brahma Sutras. So all these examples go on to show to us that Brahma Sutras are providing only the method of interpretation of the sentences from the Upanishads, which is Vedanta. It is the purpose of Brahma Sutras is not to directly tell you any premeya that is knowable. It is only to communicate to you how the prama, the knowledge which has to come from the Upanishads, has to be reached by us through the methods which come from Brahma Sutras. And he goes on to say that these methods, how did Brahma Sutras get? What was Badarayana doing? These methods are already there in the Sampradaya. They are already there in the Guru Shishya Parampara. They are already there in the teacher-student tradition. Those methods which were there in the Sampradaya, in the Parampara of already interpreting Upanishads, the way teachers and students were rightly through the methodological tools interpreting the Upanishads, they are for the purpose of people like us who have a doubt, who get doubts about how to do that. He is only collecting, he is only compiling the methods that are already available in the Sampradaya. That is what he himself claims, Badarayana, while creating the sutra, is saying. That is why whenever sutra is defined, it is defined as that which indicates suchyate anena. Sutra, what it does is, it only indicates, it only helps us to know. It does not directly tell us anything. It does not directly posit anything. It does not directly give us any knowledge. That is why Brahma Sutras are not considered as pramana. The Brahma Sutras are not directly considered as the source of knowledge. Source of knowledge is Upanishads. Source of knowledge is Vedanta. That for to reach that source of knowledge, the path laid, the method laid, the nyaya that is laid is provided by Brahma Sutras, is what we have to understand from the understanding Brahma Sutras. To while doing this, Maheshwaranji says that this logic that I am providing you does not only apply to Brahma Sutras, it applies to Jaimini Sutras also, because these two are not two separate entities. It is just the Mimamsa. One is the Purva, the other is the Uttara Mimamsa. So this approach is there in Purva Mimamsa itself, in Mimamsa itself. To establish that, let me take an example, he says, and he takes an example from Shabara Bhashya. In Shabara Bhashya, Shabara Muni, while talking about a particular sutra in Jaimini's sutras, which says that dharma comes, dharma is that which comes from Chodana Anugata. It is, there is a Chodana. The Chodana, where the Chodana is happening. Then while discussing this, Shabara Muni says that those guidances, that Chodana is guidance, Chodana is direction. So that where is the direction? Where is the guidance? Shabara Muni says that the direction is not in the Jaimini Vakyas. They are not in the Sutra Vakyas. They are in the Vaidika Vakyas. They are in the Veda Vakyas. The Veda mantras are having the guidance. These Sutra Vakyas are only providing the method of interpretation, how to reach the summary, how to reach the meaning of the Veda mantras. Only that much these Jaimini Sutras are doing. This is what Shabara Muni himself is saying. So the highest authority on Jaimini's Mimamsa, Shabara Muni himself is saying that the content of this Purva Mimamsa is not in the Jaimini's Purva Mimamsa Sutras. The content is in the Veda mantras. They are the guidance. They are the direction. And those Vaidika Vakyas are being, how to interpret them, how to understand them, how to reach at the actual essence and content of that.
The guidance is only being provided. The methods of arriving at the meanings of those Veda Vakyas, Veda Mantra Vakyas is being provided by the Jaimini Sutras. This is being said by the highest authority on Mimamsa, Shabara Muni himself. With this, we understand that the Mimamsa, whether it is Purva Mimamsa or Uttara Mimamsa that is provided in the Brahma Sutras, that it is only a method providing book, not the content providing book. It is only knowledge reaching path providing book, not the knowledge providing book. It is only a source, it is not a source of knowledge, not a pramana, but how to reach the pramana called Upanishad. The tool providing book is this. That is what from the Shabara Muni's example also we are able to understand. So after establishing all this, he comes back to Brahma Sutras and then comes to Shankara, and he says that what Shankara through his Sutra Bhashya is claiming is that Brahma Sutras are also called as Shariraka Sutras. Maheshwaranji did not say this, but for the sake of understanding of audience, I am saying Shariraka here is that which is there in the Sharira, embodied. So Shariraka Sutras are sutras about the embodied. What is embodied? Self is what is embodied. So then I will come back to Maheshwaranji. What Maheshwaranji is saying is that Shariraka, that is what is embodied, that self is one. That oneness of the self is the content of the Upanishads, of the Vedanta, of the Upanishad Vakyas. And these Upanishad Vakyas, when they are stating the oneness of that self, because people are not able to arrive at the right meaning of the Upanishad Vakyas through the Brahma Sutras, though they are providing the right method, though they are helping the right method to reach the content of the Upanishad Vakyas, because they are not able to reach it properly, using the Sampradaya, I am helping you is what Shankaracharya is claiming. So what Shankaracharya is claiming in the beginning of his Brahma Sutra Bhashya itself is that I am trying to help you to know the oneness of self that is being repeatedly mentioned in Upanishads, that has to be arrived at through the Brahma Sutras by properly using the tools that are provided in the Brahma Sutras. So for those who are not able to use the tools properly to reach the content of the Upanishads, that is oneness of the self, I am trying to help those people through my explanation how to use the tools provided in the Brahma Sutras to reach the right meaning of the Upanishads, that is oneness of the self, that is provided in the Upanishads, that is provided in the Vedanta. This is what I am doing, is what Shankaracharya is claiming. The sutras may not themselves be one full sentence. They may be half sentence. They may need another part of the sutra to combine and all that. All that method of how to combine the sutras and reach the proper method, all that is helped by Bhashyakara. That is what Shankaracharya, the Bhashyakara, is doing. So Shankaracharya's claim is also that he is helping us to reach the oneness of the self that is there in the Upanishads. So Advaita Vedanta is not directly stated in any particular sutra, in any specific sutra of Brahma Sutras directly. That is not the purpose of the book itself. The purpose of the book itself is just to provide the interpretative methods only, nyayas only, techniques only. The book does not claim, like Nyaya Sutras or Vaisheshika Sutras or Panini Sutras, it does not claim that I am telling you what is to be told. Through me you will know what is to be known. That is not what it is saying. The sutras themselves are saying that I am only trying to help you understand something else, that is Upanishads, that is the Vedanta Sutras. So that claim the Brahma Sutras are very well maintaining. And those who have questioned us, saying why Brahma Sutras directly state Advaita Vakyas, they should understand that that is not the purpose of the book, that is not the claim of the book, that is not for what that book is studied. The book is only for the tools of understanding, and Shankara is helping us
how to use these tools to realize what is actually stated in the Upanishads, that is the oneness of the self that is repeatedly stated in various Upanishad Vakyas in different Upanishads. So Shwaranji says, I think I have logically, through various arguments, I think I have successfully established the point that those who have questioned why Brahma Sutras have not directly stated anything that is Advaitic, for them, I think I have given sufficient answer to them, the right answer, and I have properly established that the purpose of the book itself is not that. That is why they are not stating Advaita Vakyas directly. Thank you. Thank you so much, Nagaraj ji, for translating this beautiful talk for us. We, of course, we feel bad that we don't know Sanskrit, but you've made it up for us by explaining to us very well what Shankara said to do in his Brahma Sutra Bhashya and what Vyasa said to do in the original Brahma Sutra. Thank you very much. Viewers, as we head towards the end of the 1-month-long festival, we have some very interesting programs tomorrow. The first session, which starts at 6 a.m. India Standard Time, we have first a video which is called A Brazilian's Insight into the Heart of Shankara's Parampara by Jonas Massetti. This is a video presentation. And the second is a live talk by Swami Paramatmananda, Challenges and Solutions to Sanatana Dharma, Visions of Adi Shankaracharya. So these two sessions we have in the morning. And in the evening, our session starts a bit early. It starts at 6:15 p.m. Indian Standard Time. And there we have a dance recital by Rukmini Vijay Kumar, Advaita in Performance. And then we have a talk by Brahma Shri Dr. Samavedam Shanmuga Sharma Garu. And the topic is Experience of Adi Shankara for Humanity. And then, of course, we have the opening remarks for the session by Harikiran Vadlamani ji, and the closing vote of thanks by Ravi Shankar Kundlapalli. So please attend both these sessions as we come to the end of this 1-month-long session on Adi Shankara. Namaste and good night.